अमरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलम् चरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवम् अज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूप विडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो नित्यसद्गतिप्राप्तये
श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजाम् अनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् Thank you.
कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्य सद्गति प्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सन्नो भवानघ चपलं मन्मथवशं अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजो सुब्रह्मण्य
एवं त्वां मे धया
पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूपाणि लीलालोक विडम्बनम् कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्य सद्गति प्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्न चपलं मन्मथवशं अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ये पठन्ति द्विजोत्तमाः।
एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूपाणि लीलालोक विडम्बनम् कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्यसद्गति प्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रं सम्पूर्णम्। Thank you.
पापिष्ठं पाहि मां प्रभो। सुब्रह्मण्य स्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति। सुब्रह्मण्य प्रसादतः इति श्री सुब्रह्मण्य स्तोत्रं संपूर्ण। आदित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्व देवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तं अचलम् चरम्। एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे। विष्णुवादनि स्वरूप विडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च। तत्तदुक्ताः कथा सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया पूजामनुग्रह्य सुप्रसन्नो भवानघ। चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो। सुब्रह्मण्य स्तोत्रमिदं पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति। सुब्रह्मण्य प्रसादतः इति श्री सुब्रह्मण्य स्तोत्रं संपूर्णम्। फलमु Thank you.
नित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्व देवाः चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तं अचलम् चरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवम् अज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूप विडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सन्नो भवानघ चपलं मन्मधवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तम ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रं सम्पूर्णम् फलमु ज्ञानप्राप्ति मोक्षप्राप्ति विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्व देवाः चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तं अचलम् चरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवम् अज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूप विडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः
ఫలము జ్ఞా